ఓం శ్రీ గురుభ్యో నమః. ఓం గణానాం త్వా గణపతిగం హవామహే కవిం కవీనాముపమశ్రవస్తవం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద హానశృణ్వన్నోతిభిస్సీదసాదనం. ఓం శ్రీ మహాగణపతయే నమః. ఓం సంచ మే మయశ్చ మే ప్రియంచ మే నుగామశ్చ మే కామశ్చ మే సౌమనసశ్చ మే భద్రంచ మే శ్రేయశ్చ మే వశ్యశ్చ మే యశశ్చ మే భగశ్చ మే దవినంచ మే యంతా చ మే దర్ధా చ మే క్షేమశ్చ మే దితిశ్చ మే విశ్వంచ మే మహశ్చ మే సంవిశ్చ మే జ్ఞాత్రంచ మే సోశ్చ మే ప్రసూశ్చ మే శీరంచ మే లయశ్చ మృధంచ మే మృధం చ మే యక్ష్మం చ మే నామయశ్చ మే జీవాదుశ్చ మే దీర్ఘాయుత్వం చ మే అనమిత్రం చ మే భయం చ మే సుగం చ మే శయనం చ మే శూషా చ మే సుదినం చ మే. ఓం శాంతి శాంతి శాంతి. ఓం నమో భగవతే రుద్రాయ. ఓం నమస్తే రుద్రమన్యవహుతోత ఇషవే నమః. నమస్తే అస్తు ధన్వనే బాహుభ్యాముదతే నమః. యాతయుషు శివతమా శివం బభూవతే తనుః. శివాశరవ్యా యాదవథయానో రుద్రమృడయా. యాతే రుద్ర శివ ధనురఘోరా పాపకాశిని. తయా నస్తనుభాషంత మయా గిరిశంత విశాగశీః. యామిషం గిరిశంత హస్తే విమర్శ్యస్తవే. శివాం గిరిత్రతాం గిరిమాహికం సేం పురుషం జగతే. శివేన వచసా త్వా గిరిసాక్షా వదామసి. యథా నః సర్వమిం జగత యక్ష్మగం సుమనా అసత్. అద్య వోచదది భక్త ప్రథమో దైవ్యో విషగ్. అహేహశ్చ సర్వాన్ జంపయన్ సర్వాశ్చ యాతు ధాన్యః. అసౌ యస్థామ్రో అరుణ ఉద భభ్ర సుమంగళః. ఏ క్షేమాగం రుద్ర అభితో దశశ్రధా సహస్రశో వైశాఖం షేడయీమహే. అసవ్యో వసర్పది నీలగ్రీవో విలోహితః. ఉతైనం గోభ అదృశన్ అదృశన్నదహార్యః. ఉతైనం విశ్వభూతాని సదృష్టో మృడయాతి నః. నమో అస్తు నీలగ్రీవాయ సహస్రాక్షాయ మేడుషేః. అథో ఏ అస్య సత్వానోహం తేభ్యో కరన్నమః. ప్రముంజధన్వనస్వముభయోరార్తియోర్జాం. యాశతే అస్త ఇషవ పరాత భగవో వప. అవతత్య ధనుస్వగం సహస్రాక్షషధేషు దే. నిషేర్యశల్యానా ముఖా శివో నః సుమనా భవ. విద్యం ధను కపర్తినో విశల్యో బాణభాగముథ. అనేషన్నస్యేషవ ఆభురస్య నిశంఖతిః. యాతే హేతిర్మేడుష్టమహస్తే బభూవతే తనుః. తయాస్మాన్ విశ్వదత్స్వమయ యక్ష్మయా పరిభుజ. నమస్తే అశ్వాయుధాయానాతతాయ ధృష్ణవే. ఉభాభ్యామృతతే నమో బాహుభ్యాం తవ ధన్వనే. పరితే ధన్వనో హేతిరస్మాన్ భృణక్తు విశ్వతః. అతో య ఇషుతిస్తవారే అస్మన్నిదేహితం. నమస్తే అస్తు భగవన్ విశ్వేశ్వరాయ మహాదేవాయ త్రయంబకాయ త్రిపురాంధకాయ
त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय शङ्कराय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय द्विषीमथे पथीनां पतये नमो नमो बभ्लुषाय विव्याधिनेनानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यैजगतां पतये नमो नमो रुद्राय तथा विनेक्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोगिदायस्तपतये वृक्षाणां पतये नमो नमो मान्द्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्छैर्घोषाय क्रन्तयते पत्तीनां पतये नमो नमः कृष्णभीधाय धावते सत्त्वनां पतये नमः। नमः सहमानाय निर्व्याधिनाव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिन इषितिमदे तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निचेरवे परिचरारण्यानां पतये नमो नमः सृगाविभ्यो जिधागुंसद्भ्यो मुष्णतां पतये नमो नमो सिंहद्भ्यो नक्तञ्चरद्रव्य प्रकृतानां पतये नमो नमः उष्णीहिने गिरिचराय कुलञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वात्विभ्यश्च वो नमो नमः आधन्भानेभ्य प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमो सयद्भ्यो विद्धद्भ्योभ्यश्च वो नमो नमः आसीनेभ्य शयानेभ्यश्च वो नमो नमः स्वभद्भ्यो जाग्रद्भ्यश्च वो नमो नमः स्थिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्य सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो श्वपतिभ्यश्च वो नमः। नमः व्याधिनीभ्यो विविध्यन्धिभ्यश्च वो नमो नमः उग्नभ्रस्तृगुं हदिभ्यश्च वो नमो नमो गृह्सेभ्यो गृह्सपदिभ्यश्च वो नमो नमो उरातेभ्यो व्रातपदिभ्यश्च वो नमो नमो घनेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महधुभ्यशुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्य सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्य कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृतुभ्यो धन्वकृतुभ्यश्च वो नमो नमो मृगयुभ्यः फणिभ्यश्च वो नमो नमः श्वभ्यः श्वपदिभ्यश्च वो नमः। ओम नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो
नीलग्रीवाय च श्रुतिखण्डाय नमः कपर्तिने च व्युक्तकेशाय नमः सहस्राक्षाय च क्षतधन्वने नमो गिरिशाय शिबिविष्टाय नमो मेढुष्टमाय चेषुमदे नमो हर्ष्वाय च वामनाय नमो भृगते च वर्षीय च नमो वृद्ध्वाय च संवृध्वने नमो अग्र्याय च प्रथमाय नमः आशवे चाजिराय नमः शीघ्रियाय च शेभ्याय नमः होम्याय च वस्धन्याय नमः श्रोतस्याय च देव्याय च नमो ज्येष्ठाय च कनिष्ठाय नमः पूर्वजाय च भरजाय नमो मध्यमाय च बगल्भाय नमो जगन्याय च भज्ञयाय नमः सौभ्याय च परिसर्याय नमो याम्याय च क्षेम्याय नमो वर्भयाय च खल्याय नमः श्लोक्याय च वसान्याय नमो वन्याय च कक्ष्याय नमः शभाय च प्रतिशभाय नमः आशुषेणाय च शूरधाय नमः शूराय च बिन्धते नमो वर्मिने च वरोधिने नमो भिल्विने च कवचिने नमः शुद्धाय च सुदसेनाय च नमो धुन्धुभ्याय च हनन्याय नमो धृष्णवे च प्रमुषाय नमो धूधाय च प्रहिताय नमो निषङ्गिनश्चेषुदिमदे नमस्ते क्षणेशवे चायुधिने नमः स्वायुधाय च सुधन्वने नमः श्रुत्याय च पत्याय नमः खाट्याय च नीप्याय नमः सोध्याय च सरस्याय नमो नाद्याय च वैशन्थाय नमः कूप्याय च वट्याय नमो वर्ष्याय च वर्ष्याय नमो मेघ्याय च वैद्यथ्याय नमः ईद्रियाय च तप्याय नमो वास्याय च रेश्म्याय नमो वास्तव्याय च वास्तुपाय च ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय नमः शङ्खाय च पशुपतये नमः उग्राय च भीमाय नमो अघ्रे वधाय च धूरे वधाय नमो हन्त्रे च हनीयसे नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे नमः शङ्कराय च महेश्वराय नमः शिवाय च शिवधराय नमः तीर्थ्याय च कौल्याय नमः पार्याय च भार्याय नमः प्रतरणाय चोत्तरणाय नमः आधार्याय च लाद्याय नमः षष्ठ्याय च फेन्याय नमः सिकथ्याय च प्रवाह्याय च नमः हिरण्याय च प्रपत्याय नमः किगुंशिलाय च क्षयनाय नमः कपर्तिने च पुलस्तये नमो घोष्ठ्याय च गृह्याय नमः स्थल्प्याय च गेह्याय नमः काठ्याय च गौहरेष्ठ्याय नमो हृदयाय च निवेश्याय नमः फगुंसव्याय च रजस्याय नमः शुष्क्याय च हरित्याय नमो लोप्याय चोल्लप्याय नमः ऊर्म्याय च सौर्म्याय नमः पर्णाय च पर्णशत्याय नमो पगर्माणाय चापि गग्नते नमः किददते जप्रकिददते नमो वकिरीकेभ्यो देवानागुं हृदयेभ्यो नमो भिक्षिनकेभ्यो नमो विचिन्वत्केभ्यो नमः हानिर्हतेभ्यो नमः हामिवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणां येषां पशूनां आभिर्मारोमो येषां किञ्चनाममत्
याते रुद्र शिवा धनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी थया नो मृडजीवसेः इमागुं रुद्राय तवसे कपर्तिनेः क्षयद्वीराय प्रपरामहे मतिं यथा न शमसद्युपते चतुष्पते विश्वं पुष्टं ग्रामे अस्मिन्ननाथुरं मृडानो रुद्रोतनो मयस्कृति क्षयद्वीराय नमसा विधेमथे यच्छं च योश्च मनुरायजे विधादश्यामदवरुद्रप्रणीतौ मानो महान्तमुदमानो अर्भकं मानवुक्षन्तु मुदमानवुक्षितं मानोऽवधि पितरं मोदमातरं प्रियमानस्तनुवो रुद्ररीरिषः मानस्थो केतनये मान आयुषु मानो गोषु मानो अश्वेषु रीरिषः वीरान् मानो रुद्रभामितो वधीर् हविष्मन्तो नमसा विधेमते आराते गोग्नमुदपोरुषग्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधि च देव ब्रूह्य च न शर्मयश्च विबर्हाः सुहिश्वतं गर्दशतं युवानं भृगन् भीममुपहत्नमुग्रं मृढाचरित्रे रुद्रस्तभानो अन्यन्ते अस्मिन् निपपन्तु सेनाः परिणो रुद्रस्य हेतिर्विणक्तु परिद्वेषस्य धुर्मदिरघ्रायोः अवस्थिरमगवद्भ्यः सन्ष्वमेढवस्तोकायतनयाय मृडया मेढुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकिरित विलोकित नमस्ते अस्तु भगवः यास्ते सहस्रहुं हेतयोऽन्यमस्मन्निपपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः प्राचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याः तेषागं सहस्रयोजने वधन्वानि तन्वसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवति नीलग्रीवाशितिखण्डाः शर्व अधः क्षमाचराः नीलग्रीवाशितिखण्डाधिवगं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्तिनः ये अन्येषु विविध्यन्ति पात्रेषु विपथो जनान् ये पदां पतिरक्षय ऐलवृद्धायव्युतः ये तीर्थानि प्रचरन्ति सुखावन्दो निषङ्गिनः य एतावन्दश्च भूयाहुंसश्च दिशो रुद्रावितस्थिरे तेषागं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषभस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रदिशेन्दशोधीर्षेन्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ध्येयं धिष्मो यश्च नो द्वेष्टितं भोजम्भे दधामि त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात्
यो रुद्रो अग्नो यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टुहि यः सुशिशुधन्वायो विश्वस्य क्षयति भेषजस्याम् यक्ष्वाहा महेशो मनसाय रुद्रं नमोभिर्देवमसुरं धुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो यगं शिवबिभर्षणः एते सहस्रमयुधं पाशाभृत्योर्मर्ताय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्योर्वे पाहि प्राणानां ग्रन्थिरसि रुद्रो माभिशान्तकः तेनानेनाप्यायस्व नमो रुद्राय विष्णवे मृत्योर्मे पाहि ॐ शान्ति शान्ति शान्तिः ॐ ॐ अग्ना विष्णु सजोषसेमा वर्धन्तु वान्गिरः धुम्नैर्वाजिभिरागदम् वाचश्च मे प्रसवश्च मे प्रयदिश्च मे प्रसिद्धिश्च मे धीदिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च म आदितं च मे वाक्ष मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च म ओजश्च मे सकश्च म आयुश्च मे जरा च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे ज्ञानि च मे स्थानि च मे फरोघोषि च मे शरीराणि च मे जैष्ठ्यं च म आधिपत्यं च मे मन्यश्च मे भामश्च मे वश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वष्मा च मे द्रागुया च मे वृद्धं च मे वृद्धिश्च मे सद्यं च मे श्रद्धा च मे जगश्च मे धनं च मे वशश्च मे द्विषिश्च मे क्रीडा च मे मोदश्च मे ज्यादं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे विद्धं च मे वेद्यं च मे भूतं च मे भविष्यश्च मे सुखं च मे सुबुधं च मे हृद्यं च म हृद्दिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मदिश्च मे सुमदिश्च मे शञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्था च मे दर्धा च मे क्षेमश्च मे दिदिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सुश्च मे प्रसूश्च मे क्षीरं च मे लयश्च मर्धं च मे मृदं च मे यक्ष्मं च मे नामयश्च मे जीवादुश्च मे दीर्घायुत्वं च मे अणमित्रं च मे भयं च मे सुखं च मे शयनं च मे शुषा च मे सुधिनं च मे च मे सोनुधा च मे भयश्च मे रसश्च मे घृतं च मे मधु च मे सग्दिश्च मे सभीदिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च म औद्भिद्यं च मे रयिश्च मे रायश्च मे
पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे खूयवाश्च मे अन्नं च मे सुक्ष मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मधुराश्च मे प्रियंगवश्च मे नवश्च मे श्यामागाश्च मे नीवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शिखधाश्च मे वनस्पतयश्च मे हिरण्यश्च मे यश्च मे शीशं च मे त्रिपुश्च मे श्यामं च मे लोहं च म अग्निश्च म आपश्च मे विवृदश्च म ओषधयश्च मे कृष्णपञ्च्यं च मे कृष्णपञ्च्यं च मे ग्राम्याश्च मे पशवहारण्याश्च यज्ञेन कल्पन्तां वृत्तं च मे विद्धिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म येमश्च म इदिश्च मे गतिश्च मे अग्निश्च महीन्द्रश्च मे सोमश्च महीन्द्रश्च मे सविता च महीन्द्रश्च मे सरस्वती च महीन्द्रश्च मे पूषा च महीन्द्रश्च मे बृहस्पतिश्च महीन्द्रश्च मे मित्रश्च महीन्द्रश्च मे वरुणश्च महीन्द्रश्च मे द्वेष्टा च महीन्द्रश्च मे धाता च महीन्द्रश्च मे विष्णुश्च महीन्द्रश्च मे अश्विनौ च महीन्द्रश्च मे मरुदश्च महीन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च महीन्द्रश्च मे अंतरिक्षं च महीन्द्रश्च मे धौश्च महीन्द्रश्च मे दिशश्च महीन्द्रश्च मे मूर्धा च महीन्द्रश्च मे प्रजापतिश्च महीन्द्रश्च मे अघोषुश्च मे रश्मिश्च मे धाभ्यश्च मे दिनिपतिश्च म उभागुंसुश्च मे अन्तर्यामश्च म ऐन्द्रभाजवश्च मे मैत्रा वरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे दिग्राहाश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पार्थ्नीवदश्च मे हारियोजनश्च मे इद्भश्च मे बर्हिश्च मे वेदिश्च मे तीक्ष्णीयाश्च मे चुरसश्च मे चमचाश्च मे घ्रावानश्च म सुरवश्च म उपरभाश्च मे दिशनवे च मे द्रोणकलशश्च मे वायव्यानी च मे भूतपृच्छ म आधवनीयश्च म आग्निध्रं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरुडोषाश्च मे पचदाश्च मे वभृदश्च मे स्वगाघारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे धौश्च मे शक्वरीरङ्गुलयो दिशश्च मे यज्ञेन कल्पन्ताम् ऋक्श्च मे सामश्च मे सोमश्च मे यजुश्च मे तीक्षा च मे तपश्च मरुतुश्च मे प्रदञ्च मे होरात्रयोः पृष्ठया बृहत्सन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रयविश्च मे त्रयवी च मे दिद्यवाच्च मे दिद्योही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यभाच्च मे तुर्योही च मे पष्टभाच्च मे पष्टोही च मे वुक्षा च मे वशा च ऋषभश्च मे वेहं च मे नड्वां च मे धेनुश्च आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् ध्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पतागुं श्रोत्रं यज्ञेन कल्पताम्
मनोयज्ञेन कल्पतां वाक्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतुष्षष्ट मे ष्टौ च मे द्वादश मे षोडश मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षष्ट्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे वाचस्स प्रसवश्च बीजस्स क्रतुश्च शुभश्च मूर्धा च वैष्णियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडा देवहुर्मनोर्यज्ञानि बृहस्पतिरुक्ता मधानि शगुंसिषत् विश्वे देवाः सूक्तवाच पृथिवी मातर्मामाहिगंसि मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगं शुश्रूषेण्याः मनुष्येभ्यस्तम देव अवन्तु शोभायै पितरोऽनुमोदन्तु। ओम शान्ति शान्ति शान्तिः। ओम